कृतसङ्कल्पितानां समेषां मनुष्याणां मनोरथानां सम्पूर्तये शिवसङ्कल्पिता शक्तिः महत्त्वपूर्णा। सङ्कल्पेन विना तु जीवनं व्यर्थं गण्यते। तावत् एषः सङ्कल्पः निरन्तरताम् अपि वाञ्छति। सङ्कल्पसिद्धे एतस्मिन् प्रति रविवासरे सम्प्रसार्यमाणे संस्कृतसाप्ताहिकीति कार्यक्रमे भवतां समेषाम् अभिवादनं कुर्वती एषा अहं निधिः तिवारी समेभ्यः श्रोतृगणेभ्यः स्वनमोवाकं समर्पयामि। श्रोतारः, जीवनस्य कल्याणार्थं प्रगतिपथि गमनार्थं च अर्थगाम्भीर्येण भरितानि सुभाषितवाक्यानि कल्याणप्रदानि भवन्त्येव। ततस्तावत् पुनीतत्रिपाठी हितकारिणम् एकं सुभाषितं श्रावयति स्ववचसा। आयान्तु, शृण्वन्तु सर्वे। यदि वहसि त्रिदण्डम् नग्रमुण्डं जटां वा, यदि वससि गुहायां पर्वताग्रे शिलायां, यदि पठसि पुराणं वेदसिद्धान्ततत्त्वं, यदि हृदयमशुद्धं सर्वमेतन्न किञ्चित्। प्रियाः गीतप्रेमिणः श्रोतारः, ईश्वरीय अनुकम्पया सिद्धाः मनुष्याः मनीषिणः च तस्य विधातुः पराक्रमशक्तेः उत वा महात्म्यस्य गायनं स्तोत्ररूपेण कुर्वन्ति इति। अतः एकं स्तोत्रम् आदाय उपस्थितोऽस्ति अस्माकं सहयोगी नरेन्द्र दत्त सीमवालः। भजे व्रजैकमण्डनं समस्तपापखण्डनं, भजे व्रजैकमण्डनं समस्तपापखण्डनं, स्वभक्तचित्तरञ्जनं सदैव नन्दनन्दनं, सुभिक्षगुच्छमस्तकं सुनादवेणुहस्तकं, अनङ्गरङ्गसागरं नमामि कृष्णनागरं, भजे व्रजैकमण्डनं समस्तपापखण्डनम्। श्रोतृगणाः, अधुना आयाता साप्ताहिकी वार्तावेला, यस्यां भवद्भिः श्रोष्यन्ते देशविदेशयोः जायमानाः घटनाः अथवा व्यतीताः विषयाः। स्ववाण्या सह साप्ताहिकी वार्ताः कथयति सम्प्रति अस्मदीया सहयोगिनी कामना झा। प्रधानमन्त्री नरेन्द्र मोदी आशां प्रकटितवान् यत् संसदः शीतकालिकं सत्रं लाभकारी भविष्यति, अपि च रचनात्मकं विचारविमर्श अपि भविष्यति। अङ्गीकृतस्य संविधानस्य गतसप्ताहे 75तमः वार्षिकदिवसः समाचरितः। केन्द्रप्रशासनेन 15 राज्येभ्यः आपत्तिशमनाय क्षमतानिर्माणपरियोजनाभ्यः च 15,100 कोटि रूप्यकाणि अनुमोदितानि। रांचीनगरे झारखण्डमुक्तिमोर्चा दलस्य नेता हेमन्त सोरेनः चतुर्थवारं मुख्यमन्त्रिपदाय शपथवचनं स्वीकृतवान्। 55तमः भारत अन्ताराष्ट्रिय चलच्चित्रमहोत्सवः गोवायां सम्पन्नः। भारतीय पैरा एथलीट क्रीडिका रीनचेन युडोलः बहरीन नगरे आयोजितायां प्रथमायां विश्व पैरा पुंसे ताइक्वांडो चैंपियनशिप प्रतिस्पर्धायां कांस्य पदकं विजित्य ऐतिह्यं विरचितवती। श्रुतिर्विभिन्ना स्मृतयो विभिन्ना, नैको मुनिर्यस्य वचः प्रमाणम्। धर्मस्य तत्त्वं निहितं गुहायां, महाजनो येन गतः स पन्थाः। श्रोतृसमूहाः, सत्सङ्गतिः एव एकमात्रं साधनं भवति, या हि अज्ञानस्य कल्पितभ्रामकधारणानां च प्रतिकूलस्थितेः मुक्तिं प्रयच्छति। अस्तु, तावत् मनुष्याणां जीवने गुरूणां स्थानमपि तादृशमेव अस्ति, यस्य मार्गानुसरन् मानवः स्वकल्पितं लक्ष्यं प्राप्नोतीति। अस्मिन् प्रभागेऽपि अद्य अस्माभिः सह उपस्थिताः वर्तन्ते श्री लालबहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालये वेदविभागाचार्यपदम् अलङ्कुर्वन्तः प्रोफेसर रामानुज उपाध्याय महाभागाः, यस्य ज्ञानसागरेण वयं निश्चप्रचं लाभान्विताः भविष्यामः।
बृहत्साम तथा साम्नां गायत्री छन्दसामहं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः। प्रियाः देववाणी समुपासकाः श्रोत्रीवर्याः, भगवतः विष्णोः परमप्रिये मार्गशीर्षमासे आकाशवाण्यां संवादाय अद्य अस्माभिः सह विराजन्ते नवदेहलीस्थे श्री लाल बहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालये वेद विभागाचार्याः परमादरणीयाः प्रोफेसर रामानुज उपाध्याय वर्याः। उपाध्याय महोदयानां हर्षातिरेकाभिनन्दनवचोभिः आकाशवाणी पक्षतः अहं सुरेश चन्द्र शर्मा हार्दिकम् अभिनन्दनं स्वागतं च वर्तामहे। हृदयेन अनुगृहीतोऽस्मि। मान्यवर्याः, संवाद प्रभागस्य एतस्य प्रथमे अंशे प्रश्नः यत् किं नाम जीवन मूल्यम् एतस्मिन् विषये श्रोतारः ज्ञातुमिच्छन्ति। साम्प्रतं वर्यान् एषते प्रश्नः। तत्र जीवनमूल्ये पदद्वयं वर्तते। तत्र आदौ मूल्यपदार्थः कः। मूल्यं कस्यापि व्यक्तेः मूलगुणत्वेन बोध्यते। इदञ्च अमूर्तं तिष्ठति, जनानाम् आचरणेन मूर्तरूपं गृह्णाति। अर्थात् आचरणेनैव जनानां जीवने मूल्यानि विकसन्ति। मूल्यैरेव व्यक्तिनिर्माणं, परिवारनिर्माणं, समाजनिर्माणम् एवं सोपानपरम्परया राष्ट्रनिर्माणं भवति। व्यक्तिनिर्माणं, परिवारनिर्माणं, समाजनिर्माणं वा? एभिरेव मूल्यैः विश्वस्मिन् विश्वे मानवतायाः स्वरूपं समायाति। साम्प्रतं मूल्यशब्दस्य प्रयोगः आधुनिकैः शिक्षाविद्भिः प्रयुज्यते। ह्यूमन् वैल्यू अस्यैव अनुवादः इति अहं मन्ये। एतस्य एव अनुवादः। ओम्। बहु समीचीनं महोदयाः। सम्प्रति प्रश्नः यत् जीवनमूल्यस्य चर्चा वेदेषु केन प्रकारेण प्रख्यापिता, तस्य किं स्वरूपं श्रोतारः एतस्मिन् विषये ज्ञातुमिच्छन्ति। साधु पृष्टं भवद्भिः। वैदिकवाङ्मये मूल्यपदस्य स्वरूपं धर्मपदेन स्वीकृतमस्ति। तत्र प्रमाणं किम्? अर्थात् जीवनमूल्यानाम् उपदेशः धर्मपदेन कृतो वर्तते। इत्यत्र कारणं किम्? मूल्यबोधस्य धारयिता धर्म एव। अतएव उक्तं श्रीमद्भागवते यत्साधारण संयुक्ते सधर्म इति निश्चयः। अथापि सधर्म इति निश्चयः। ओम्। अथापि मूल्यम् आचारेणैव सम्बद्धमस्ति, न तु केवलम् उपदेशमात्रेण। अतएव उक्तम् आचारः प्रभो धर्मः। आचारः प्रभो धर्मः। एवमेव नास्ति, स वै पुंसां परो धर्मः। अर्थात् पुंसां परो धर्मः यदस्ति, अत्र धर्मपदेनैव तज्जीवनमूल्यं वर्तते इत्यस्माकम् आशयः। प्रसङ्गेऽस्मिन् समेषां मानवानां कृते अनिवार्यत्वेन पालनाय जीवनमूल्यानाम् अनुकथनं श्रीमद्भागवते भगवताभ्यासेन एवम् उक्तं। सत्यं, दया, तपः, शौचं, तितिक्षेक्षा, शमो, दमः, अहिंसा, ब्रह्मचर्यं च त्यागः, स्वाध्याय आर्जवम्। बहु समीचीनं। नृणामयं परो धर्मः समेषां समुदाहृतः। अयमेव धर्मः जीवनमूल्यपदेन गृह्यते। बहु समीचीनं प्रख्यापितं भवद्भिः महोदयाः। सम्प्रति प्रश्नः यत् जीवनमूल्यस्य प्रारम्भं सर्वादौ परिवारे भवति, तत्र केन प्रकारेण भाव्यम् एतदर्थं वेदेषु किमुपदिष्टं ज्ञातुमिच्छामः। साम्प्रतं नूनम् अयं प्रश्नः भवतां रुचिकरः। तत्र भगवती श्रुतिः वदति अथर्ववेदे कथं जीवनमूल्यस्य आचरणं परिवारे अस्माभिः क्रियते। तत्र श्रुतिः कथयति अनुव्रतः पितुः पुत्रो मात्रा भवतु सम्मनाः, जायापत्ते मधुमतीं वाचं वदतु शान्तिवाम्। अर्थात् पुत्रः पितुः अनुकूलकर्मा स्यात्, पुत्रः वश्यः स्यात्, माता च पुत्रादिषु समानमनस्का भवेत्, भार्या भर्त्रे सुखयुक्तां वाचं वदेत्। अपि च मा भ्राता भ्रातरं द्विक्षन्, मा स्वसारमुत स्वसा, सम्यञ्च सभ्रता भूत्वा वाचं वदत भद्रया। बहु समीचीनम्। अयमेव मानवमूल्यधर्मः। अर्थात् सोदरो भ्राता दायभागादिनिमित्तेन भ्रातृविषयकम् अप्रियं मा कुर्यात्। साम्प्रतम् इदमेव दृश्यते। समीचीनम्। भगिनीमपि मा द्विष्यात्,
ते सर्वे भ्रात्रादयः समानकर्माणो भूत्वा कल्याणीं वाचं वदन्तु। विचारितां तावत् किम् इतोप्यधिकं जीवनमूल्यं भवति। यदि परिवारस्य एतादृशः परिवेशः स्यात् तर्हि नूनमेव समाजोऽपि परिष्कृतो भविष्यति। समाजोऽपि परिष्कृतो भविष्यति। नूनं समीचीनम्। महोदयाः, सम्प्रति प्रश्नः यत् शिक्षया सह जीवनमूल्यस्य कः सम्बन्धः, एतस्मिन् विषये अस्माकं श्रोतारः ज्ञातुमिच्छन्ति। सर्वादौ विचारितां तावत् शिक्षा का हि शिक्षा। मनुष्यस्य अन्तर्निहितशक्ते उन्मेष साधनमेव शिक्षा इति शिक्षायाः कश्चन लक्षणः। अत एव अस्माकं वेदेषु अयं विषयः साधु प्रतिपादितः। स्वाध्याय प्रवचनाभ्यां न प्रमदितव्यम्। गुरुकुले अधीयानानां छात्राणां समावर्तनावसरे भावी जीवनयापनाय गुरुः शिष्यान् उपदिशति। अयमेव गुरुशिष्यसम्बन्धः। ओम सम्बन्धः। एतत् साम्प्रतमपि दीक्षान्ते समनुष्ठीयन्ते। तद्यथा सत्यं वद, धर्मं चर, स्वाध्यायान् मा प्रमदः, सत्यान्न प्रमदितव्यम्, धर्मान्न प्रमदितव्यम्, भूत्यै न प्रमदितव्यम्। अयमेव धर्मः। ये च धर्माः अत्र प्रतिपादिताः ते सर्वेपि जीवनमूल्यपदेन गृह्यन्ते। शिक्षया सह अयमेव साधु सम्बन्धः। एतानि वाक्यानि मूल प्रभावत्वेन अधिकारितानि सन्ति। ओम जीवनमूल्यभूतानि सन्ति एतानि। संक्षेपेण आशयः प्रकाश्यते। सर्वदा सत्यभाषणं कर्तव्यम्, यतः सत्यम् अमृतं भवति। अत्र इदमप्यवधेयं यत् सत्याचरणेन मनुष्योऽपि देवत्वम् उपैति। अतएव धारयति। ओम प्राप्नोति इत्यर्थः। अतएव अस्माकं कर्मकाण्डधियापि श्रौतकाले इदमहम् अनृतात् सत्यम् उपैमि, अर्थात् मनुष्यभावात् देवभावं प्राप्नोमि। यतोहि सत्यसंहिता वै देवाः अनृतं मनुष्याः इति प्रतिपादितम्। अमृतं मनुष्याः। तो शिक्षया सह नूनं कश्चन तत्सम्बन्धः सुतरां प्रतीयते जीवनमूल्यस्य। बहु समीचीनं प्रख्यापितं भवद्भिः। सम्प्रति मान्यवर्याः प्रश्नः यत् साम्प्रतं सर्वत्र जीवनमूल्याभावे एव अशान्तिर्दरीदृश्यते। देशे विदेशेषु च युद्धस्थितिः प्रायेण अवलोक्यते। इत्यत्र किं कारणं, किमस्य समाधानं, वयं ज्ञातुमिच्छामः। मान्याः साधुपृष्टं भवता अस्मिन् वाङ्मये अनन्तानि जीवनमूल्यानि सङ्केतितानि सन्ति। नायं तादृशः कालः। साम्प्रतं ते हिनो दिवसागताः यदा माता पितृपितामहादीनां शुश्रूषया आशीर्वादावाप्तिः परमश्रेयसे मन्यते स्म। तदानीं समये अद्य तु अनेकेषां समृद्धानां सुसज्जितगृहेषु अपि एतेषां कृते स्थानाभाव एव जायते। ते वृद्धगृहेषु प्रेष्यन्ते। कुत्रचित् गृहस्य उपेक्षिते कोणे जीवननिश्वासान् गणयन्ति। परञ्च तेषां कृते वृद्धाश्रमाः अपि अस्माभिः दरीदृश्यन्ते। अपि च पतिपत्न्यात्मके परिमिते परिवारेऽपि अनुभूयते एतत् विघटनात्मको रोगः अनुदिनं वेगेन संक्रममाणः परिलक्ष्यते। संसारे परिव्याप्ताः सुरक्षा, संवेदना, सहानुभूतिः, सहिष्णुता, सेवापरायणतादयः गुणाः लुप्तप्रायाः सञ्जाताः। कलहायमानम् अहमिका प्रधानं पारिवारिक पर्यावरणम् असुरक्षा, घृणा, कटुतादिभिः प्रदूषितम्। अतः आसां समस्यानां निवारणाय एष जीवनमूल्यानाम् उपदेशः अस्माकं महर्षिभिः वैदिक वाङ्मये प्रोक्तम्। किं तत्र अहिंसा, सत्यमस्तेयम्, शौचमिन्द्रियनिग्रहः, एतं सामासिकं धर्मं चातुर्वर्णे ब्रवीन् मनुः। एतेषां समेषां ये च धर्माः सन्ति ते सामान्यतया समेषां धर्मः, मनुष्याणाम् अयं धर्मः स एव धर्मः मानवमूल्यपदेनाभिधीयते। एतेन शान्तिः अपि स्थापयितुं शक्यते। यतोहि मानवतायाः मूलपरिचायिका अहिंसा अस्ति। अस्माकं राष्ट्राय आचरण संविधानतया इयं राजते। अतएव श्रूयतां सर्वधर्मस्वं श्रुत्वा चाप्यवधारिताम् आत्मनः प्रतिकूलानि परेषां न समाचरेत्। बहु समीचीनं। मान्यवर्याः, वेदेषु जीवनमूल्यम् अधिकृत्य भवद्भिः प्रख्यापितैः परमप्रियवचोभिः वयं धन्याः।
आकाशवाणी पक्षतः एकवारं पुनः हार्दाः धन्यवादाः, सादरं प्रणामाः, नमो नमः। अत्रागमनेन अहमपि कृतकृत्यताम् अनुभवामि। अथ च अत्रे च कर्मिणः सहकर्मिणः सन्ति, अधिकारिणः सन्ति, ये च श्रोतारः अस्माकं सन्ति, तेभ्यः सर्वेभ्यश्च पौनः पुन्येन साधुवादाः प्रदीयन्ते। धन्यवादः, नमस्कारः। जयतु भारतं, जयतु संस्कृतम्। धन्यता वचांसि समर्पयामि महाभागेभ्यः। श्रोतारः, सम्प्रति प्रभागः समागतः संस्कृत दिग्दर्शन प्रभागस्य, यो हि प्रस्तूयते अस्मदीयेन सहयोगिना पुरुषोत्तम शर्मणा। आयान्तु मिलित्वा शृणुमः वयम्। मंगलवासरे नवंबर मासस्य 26 दिने संविधान दिवसस्य अवसरे राष्ट्रपतिः द्रौपदी मुर्मू भारतीय संविधानस्य संस्कृतानुवाद संस्करणस्य विमोचनं कृतवती। संसद भवने आयोजिते कार्यक्रमे नैकेषां राजनेतॄणाम् उपस्थितौ अयं कार्यक्रमः समायोजितः। शुक्रवासरे नवंबर 29 उत्तराखण्ड संस्कृत विश्वविद्यालयस्य 11 दीक्षान्त महोत्सवः आमानितः। उत्तराखण्डस्य राज्यपालः सेवानिवृत्तः लेफ्टिनेंट जनरल गुरमीत सिंहः उपाधयः प्रदत्तवान्। नवदिल्लीस्थे श्री लाल बहादुर शास्त्री केंद्रीय संस्कृत विश्वविद्यालये नवंबर 25 10 दिवसीया आत्मरक्षा कार्यशाला सम्पन्ना। अस्यां कार्यशालायां 80 प्रतिभागिभिः आत्मरक्षायाः विशिष्टोपायाः परिज्ञाताः। प्रियाः बालाः, मार्गान् प्रति सुरक्षा अत्यावश्यकी। भवतां कृते मार्गसुरक्षा सम्बद्धाम् एकां कवितां श्रावयति अस्माकं सहयोगिनी साधना शर्मा। बालाः, अद्य अहम् एकां कवितां श्रावयामि। कवितायाः शीर्षकः अस्ति यानानां नियमः। यानं याति यानं याति यानं याति भोः, विविधं विविधं यानं, नानावर्णं यानं, विविधं विविधं यानं, नानावर्णं यानं। पश्यतु मार्गे एषः दीपः अस्ति भोः, रक्तः पीतः हरितः वर्णः अस्मिन् भोः। रक्तः दीपः वदति विरम विरम विरम, पीतः दीपः वदति प्रतीक्षां कुरु। हरितः दीपः वदति चल गच्छ मार्गे भोः, मार्गस्तव भवतु शुभाय सदा। मार्गस्तव भवतु शुभाय सदा। प्रिय मित्राणि, अधुना एकं भारतं श्रेष्ठं भारतम् इत्येतस्मिन् अनुभागे दीपक सोलंकी हिंदी, गुजराती, मराठी, बांग्ला इत्यादिषु भाषासु विविधानि वाक्यानि प्रवदन्ति। आगच्छन्तु मित्राणि, परस्परेण मिलित्वा अनुभागम् एनं शृणुमः। मेहनत ही मनुष्य का आभूषण है। हिंदी, उद्योगो नरभूषणम। संस्कृत, મહેનત એ માણસનું રત્ન છે। ગુજરાતી, પરિશ્રમ હે જ મનુષ્ય છે આભૂષણ હોય। મરાઠી, પરિશ્રમી મનુષ્યર अलंकार। बांग्ला, मेहनत नहीं मनुष्य को आभूषण हो। नेपाली, विद्या के बिना कोई सुख नहीं है। हिंदी, न विद्यया विना सौख्यम। संस्कृत, ज्ञान विना सुख નથી। गुजराती, विद्या सिवाय सुख नहीं। मराठी, विद्या छाड़ा सुख नहीं। बांग्ला, विद्या को विना सुख छैन। प्रियाः श्रोतारः, साम्प्रतम् एतेषां प्रभागानां प्रस्तुतेः अनन्तरं समयो व्यतीतो जातः, परञ्च भवतां समेषां प्रतिपुष्टिप्रक्रियाः अस्मान् सर्वदा आसप्ताहं नैरन्तर्येण प्रेरयति। तावत् कार्यक्रमं प्रति स्वीयमनोविचारान् अस्माकं ईमेल सङ्केते nsdsanskrit@gmail.com इत्यत्र सम्प्रेष्य अनुगृहीतं कुर्वन्तु कृपया। तावत्पर्यन्तं पुनर्मिलिष्यामः। नमो नमः। शुभं मङ्गलं च।